पितापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्विषां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमानने रसस्वरूप निरूपण संबद्धः ग्रंथः विचार्यते। तत्र अभिनवगुप्तस्य मते भट्टनायकस्य मते नव्यस्य मते च रसपदार्थः कः इति विचारितम्। तत्र सिंहावलोकनं यदि विधीयते तर्हि निष्कर्षतः वक्तुं शक्यते यत् सामाजिकस्य साधारण्येन प्रतीयमानः साधारणीभूतः रत्यादिः भावः रसः अभिनवगुप्तेन भट्टनायकेन च प्रतिपादितः। भट्टनायकस्य मते अभिनवगुप्तस्य च मते यद्यपि प्रतिपादनस्य रीतिः व्यापारकल्पनस्य च भेदः वर्तते, किन्तु सामाजिक निष्ठा एव रतिः, सामाजिक निष्ठाः एव रत्यादयः रस शब्देन उक्ताः। किन्तु तृतीये नव्यमते शकुन्तला विषया या रतिः वर्तते, शकुन्तलादि विषयकाः ये रत्यादयः भावाः सन्ति, ते एव रस शब्देन उक्ताः। एते शकुन्तलादि विषयकाः रत्यादि भावाः सहृदयात्मनि दोष विशेष वशात् उत्पद्यन्ते। एते भावाः अनिर्वचनीयाः सन्ति। एवं सामाजिक निष्ठाः अनिर्वचनीयाः शकुन्तलादि विषयक रत्यादयः रस शब्देन प्रतिपादिताः सन्ति। इत्थं भट्टनायकस्य अभिनवगुप्तस्य नव्यस्य च मते रस पदार्थः रत्यादि रूपः स्थायी भावः एव वर्तते। एवं मतत्रये
साम्यम अस्ति रत्यादि स्थायी भावः एव रसः। इदं तु अन्यत् यत् अभिनवगुप्तस्य भट्टनायकस्य च मते साधारणीकृतः रत्यादि भावः सहृदयगतः रसः, किन्तु नव्यमते शकुन्तलादि विषयकः दोष विशेषजन्यः सहृदयात्मनिष्ठः रत्यादि ही रसः वर्तते। एवं स्थायी भावस्य रसपदबोध्यता मतत्रये स्वीकृता। रसगंगाधरे अग्रिमं रसस्वरूप विषयकं चतुर्थं मतं वर्तते। अस्य चतुर्थमतस्य पूर्वमतेभ्यः विशेषः वर्तते, भेदः वर्तते यत् अत्र रत्यादि स्थायी भावः रसशब्देन न निगदितः, अपितु रत्यादि स्थायी भावानां यः वर्तते बोधः, ज्ञानम् सहृदयगतः सहृदयात्मनि उत्पन्नः यः रत्यादि स्थायी भावानां बोध विशेषः ज्ञान विशेषः स ज्ञान विशेषः एव रस पदार्थः स्वीकृतः अस्ति। अत्र चतुर्थमत संबद्धः ग्रंथः एवं वर्तते। परे तु अन्ये तु इति आरभ्य अग्रे वर्तते अभ्युप वदन्ति इति अध्याहारः कर्तव्यः। अत्र तो अन्ये ये सन्ति चतुर्थमतवादिनः ते एवं वदन्ति। पूर्वं नव्यमते दृष्टं यत् सामाजिके अनिर्वचनीयस्य रत्यादेः ज्ञानं स्वीकृतम्, अर्थात अनिर्वचनीयः रत्यादिः तत्र सामाजिकात्मनि उत्पन्नः। वेदांती मते शुक्तिकायां अविद्यावशात् उत्पन्नस्य अनिर्वचनीयस्य सत्वेन असत्वेन च वक्तुम् अशक्यस्य रजतस्य ख्यातिः भवति, ज्ञानं भवति। दर्शनशास्त्रे भ्रमात्मक ज्ञानस्थले पंचख्यातयः
स्वीकृताः सन्ति। तत्र वेदान्तिनाम् अनिर्वचनीय ख्यातिः अस्ति। अर्थं विना ज्ञानं न भवति, अतः शुक्तिकायां रजतस्य उत्पत्तिः स्वीक्रियते। शुक्तिकायाम् उत्पन्नं यत् वर्तते रजतम् अनिर्वचनीयं, तस्य एव ख्यातिः भवति, ज्ञानं भवति, प्रतीतिः भवति। इदं रजतम् इति। तो अनिर्वचनीयता ख्यातिः नव्यमते स्वीकृता। एतस्मिन् प्रसंगे यद्यपि विषयान्तरं भवति, तर्हि अपि साहित्यं जिज्ञासुभिः दर्शनशास्त्रे प्रसिद्धाः पंचख्यातयः ज्ञातव्याः। तो अनिर्वचनीयस्य रजतस्य ख्यातिः इति वेदान्ति मतम्। द्वितीया ख्यातिः अस्ति आत्मख्यातिः। आत्मनः ख्यातिः ज्ञानम्। इदं बौद्धमतं वर्तते। अत्र आत्मशब्देन ज्ञानं विज्ञानं ज्ञातव्यं। विज्ञानवादी बौद्धमते बहिः प्रतीयमानाः घटपटादयः पदार्थाः विज्ञानरूपाः एव सन्ति, अतः ते भ्रमरूपाः सन्ति। बाह्याः घटपटादयः पदार्थाः विज्ञानरूपाः सन्ति, अतः आत्मरूपाणां विज्ञानरूपाणां घटपटादीनां ख्यातिः भवति, ज्ञानं भवति। तो आत्मख्यातिः अस्ति। तृतीया ख्यातिः वर्तते असत्ख्यातिः। शून्यवादिनां बौद्धानां इदं मतम् अस्ति। तेषां मते सर्वं शून्यं वर्तते, सर्वं शून्यं शून्यम् इति महात्मना बुद्धेन अनुभूतम्। तो असत् यः वर्तते, असत् यदस्ति, शून्यं यदस्ति, तत् शून्यम् एव घटपटादि रूपेण भासते। अतः असतः शून्यस्य घटपटादि रूपेण असत्पदेन बोध्यस्य कस्यचन पदार्थस्य शून्य पदार्थस्य घटपट प्रभृति रूपेण ख्यातिः भवति। तो असत् ख्यातिः वर्तते। अपरा ख्यातिः वर्तते अन्यथा ख्यातिः। एषा नैयायिकानां मतं वर्तते। शुक्तिकायां रजतं यदस्ति तत् रजतं वस्तुतः नास्ति, किंतु चाकचिक्य दोषवशात्
अन्यत्र दृष्टस्य रजतस्य यः संस्कारः वर्तते तेन दोष विशेष वशात् शुक्तिका एव अन्यथा रजतत्वेन प्रकारेण रजत रूपेण ज्ञाता भवति। वस्तुतः शुक्तिकायां रजतत्वं नास्ति। तो दोष विशेष वशात् शुक्तिकादि पदार्थस्य अन्यथा रजतत्वेन ज्ञानं भवति। तत्र शुक्तिकायां रजतत्वस्य यत् ज्ञानं वर्तते तत्र संस्कारजन्यं यत् रजत ज्ञानं भवति तदेव सन्निकर्षः ज्ञानलक्षण सन्निकर्षः भवति एवं अन्यथा ख्यातिः। अन्य प्रकारेण शुक्तिकात्वेन सन्नपि शुक्तिका पदार्थः रजतत्वेन भाषते इति अन्यथा ख्यातिः नैयायिकानां वर्तते। मीमांसकानां भवति अख्यातिः। ते कथयन्ति यद् वस्तुतः भ्रमात्मकं ज्ञानं न भवति। इदं रजतं शुक्तिकया सह चक्षुरिन्द्रियस्य संबंधः यदा भवति तदा इदं रजतम् इति ज्ञानं जायते। अत्र वस्तुतः इदं शब्देन बोध्यः यह वर्तते सुक्तिका पदार्थः। तेन सुक्तिका पदार्थेन सह वस्तुतः चक्षुरिन्द्रियस्य सन्निकर्षः अस्ति, न तु रजत पदार्थेन। तत्र ही रजतं नास्ति। अत्र ज्ञानद्वयं वर्तते। इदं विषयकं यत् ज्ञानं वर्तते तत्तु प्रत्यक्षात्मकं वर्तते। तज्ज्ञानं चक्षुरिन्द्रिय सन्निकर्षजन्यम् अस्ति, किन्तु चाकचिक्य दोषवशात् आत्मनि यह रजतस्य संस्कारः वर्तते स रजतः संस्कारः प्रबुद्धः भवति, तेन रजतस्य स्मरणं भवति। तो आत्मनि तु रजतस्मरणं वर्तते। तो रजतम् इति ज्ञानं स्मरणात्मकं ज्ञानम् अस्ति। एवं इदं विषयकं शुक्ति विषयकं यत् ज्ञानं तत् प्रत्यक्षात्मकं वर्तते। एतादृशे स्थले ज्ञानद्वयं वर्तते, किन्तु अनयोः ज्ञानयोः यः भेदः वर्तते, रजत विषयकं ज्ञानं स्मरणात्मकं वर्तते संस्कारजन्यत्वात्, शुक्तिका विषयकं ज्ञानं प्रत्यक्षं वर्तते इंद्रिय सन्निकर्षजन्यत्वात्, इंद्रियजन्यत्वात्। तो अनयोः ज्ञानयोः भेदः अस्ति, किन्तु दोष विशेषवशात् अनयोः ज्ञानयोः भेदस्य
अग्रह भवति, अर्थात भेदस्य ज्ञानम न भवति, द्वयोः ज्ञानयोः भेदस्य ज्ञानम न भवति। अतएव शुक्तिकायां रजतम ग्रहीतुम प्रवृत्ति ही भवति। तब भेदाग्रह द्वयोः ज्ञानयोः अत्र भेदाग्रहः वर्तते, वस्तुतः भ्रमात्मकं किमपि ज्ञानं नास्ति। तब भेदस्य अग्रहः एव अज्ञानम् एव अत्र अख्याति शब्देन उक्तम्। अख्याति नाम ज्ञानस्य अभावः। कस्य ज्ञानस्य अभावः? तर्हि प्रत्यक्षात्मक स्मरणात्मक ज्ञानयोः भेदस्य ज्ञानस्य अभावः। प्रत्यक्ष स्मरणात्मक प्रतियोगिकः यः वर्तते भेदः वस्तुतः तस्य अख्याति भवति, अज्ञानं भवति। एवं भ्रमात्मक ज्ञानस्थले पंच ख्यातयः प्रसिद्धाः सन्ति। तदुक्तं वर्तते आत्मख्यातिरसत्ख्यातिः, अख्यातिः ख्यातिरन्यथा, तथा निर्वचनीय ख्याति ख्यातिः इत्येतत् ख्याति पंचकम्। अत्र अनिर्वचनीयता ख्याति ही वेदांति मतम अवलंब्य तृतीय रसस्वरूपे प्रतिपादितम्। अनिर्वचनीयस्य रत्यादेः तत्र उत्पत्ति भवति, तस्यैव ख्याति भवति, ज्ञानं भवति। किंतु परेतु इति यन्मतं वर्तते तत् अनिर्वचनीय ख्यातिं न स्वीकरोति, वेदांत मतं न स्वीकरोति। किंच काव्ये व्यंजना व्यापारम अपि न स्वीकरोति। अतएव पंक्तौ उक्तम् व्यंजन व्यापारस्य अनिर्वचनीय ख्यातेश्च अनभ्युपगमे अस्वीकारे अपि। तृतीय मते व्यंजन व्यापारस्य अनिर्वचनीय ख्यातेश्च वो अभ्युपगमः नास्ति। तर्हि का ख्याति स्वीक्रियते? तो मूले तु नास्ति, किंतु न्यायमतम् अवलंब्य अन्यथा ख्याति एव अत्र स्वीकर्तुं शक्यते। तदुक्तं व्यंजनस्य अनिर्वचनीय ख्यातेश्च अनभ्युपगमेपि अस्वीकारेपि। किं भवति? यथा न्यायमते दोषवशात् अविद्यमान रजतायामपि शुक्तौ रजतत्वस्य प्रतीति भवति, तथा सामाजिकस्य आत्मनि शकुन्तला विषयक रत्यादि नास्ति, किंतु दोष विशेष वशात् शकुन्तलादि विषयक रत्यादि
भाषते। वस्तुतः सामाजिकात्मनि शकुंतलादि विषयक रत्यादि नास्ति। तो दोष विशेषात् सहृदये भ्रमात्मकं ज्ञानं भवति। तो रत्यादीनां ज्ञानम् एव तत्र रसः उच्यते। इदं ज्ञानं कीदृशम्? अस्मिन् ज्ञाने किं विशेषणम्? कः पदार्थः विशेष्यः? तर्हि उच्यते सहृदयः दोष विशेष वशात् आत्मानम् अनुभवति यत् शकुंतला विषयक रतिमान दुष्यन्तः अहम्। शकुंतला विषयक रतिमान यः वर्तते दुष्यन्तः, तस्य दुष्यन्तस्य अभेदः सामाजिकात्मनि भाषते। अत्र यह बोधः भवति तत्र दुष्यन्तादीनां तादात्म्यस्य अभेदस्य अवगाहनं भवति। तर्हि उक्तं प्राक् उक्तः यः वर्तते दोषः तस्य महिम्ना स्वात्मनि सामाजिकानाम् आत्मनि स्वशब्देन अत्र सामाजिकाः ग्राह्याः। तत्र दुष्यन्त तादात्म्यावगाही दुष्यन्तादीनां तादात्म्यम् अभेदः यह वर्तते तम यह अवगाहते अर्थात विषयी करोति स भेदः स बोधः। तो दुष्यन्तादि तादात्म्य विषयकः एवं शकुंतलादि विषयक रत्यादि मान शकुंतलादि विषयकाः रत्यादयः कुत्र सन्ति? ते सन्ति वास्तव दुष्यन्तादौ ते सन्ति। तो शकुंतला विषयाः रत्यादयः ये सन्ति ते सन्ति दुष्यन्तादि नाम आत्मनि आत्मसु वा सन्ति। तर्हि शकुंतलादि विषयक रत्यादि मान शकुंतलादि विषयक रत्यादि विशिष्टः कः वर्तते? दुष्यन्तादि। तो शकुंतला विषयक रत्यादि मत शकुंतला विषयक रत्यादि मान यह वर्तते दुष्यन्तः तेन शकुंतला विषयक रत्यादि मता या मतः दुष्यन्तस्य अभेद बोधः यह सामाजिकात्मनि जायते स रसः उच्यते। अयं बोधः मानसः अस्ति। मनः मनोजन्यः अयं बोधः वर्तते।
मानसः बोधः अस्ति। अयं बोधः काव्यार्थ भावना जन्मायस्ति। काव्यस्य योऽर्थः अर्थात् काव्यार्थाः ये विभावादयः सन्ति तेषां भावनया जन्म यस्य स काव्यार्थ भावना जन्मा मानसः बोधः। अयं बोधः विलक्षण विषयताशाली अस्ति। काव्यार्थ भावना जन्यत्वेन अस्य बोधस्य विषयः यः वर्तते शकुन्तलादि विषयकरत्यादि मद दुष्यन्ताभेदः। अयम् अभेदः विलक्षणः विषयः अस्ति काव्यार्थ भावना प्रयोज्यत्वात्। तो काव्यार्थ भावना जन्य बोधस्य विषयता शकुन्तलादि विषयक रत्यादि मद दुष्यन्ता भेदे अस्ति। अत्र दुष्यन्तादयः ये विषयाः सन्ति बोधस्य ये विषयाः सन्ति रत्यादयः ये विषयाः सन्ति दुष्यन्तस्य अभेदरूपः यः विषयः वर्तते स काव्यार्थ भावना जन्य बोध विषयः अस्ति न तु प्रमाणान्तरजन्य बोधस्य विषयः वर्तते। अन्येन प्रमाणेन यः बोधः जायते तस्य विषयः नास्ति। अतः विलक्षण विषयकः अयम् अस्ति। प्रमाणांतर जन्य बोध विषयता यत्र भवति सा विषयता या अस्ति ततः विलक्षणा विषयता अत्र भवति। अत्र न्यायमते रत्यादयः ये सन्ति रागादि रूपाः गुणरूपाः ते समवाय संबंधेन दुष्यन्तादौ तिष्ठन्ति दुष्यन्तादि पदवाच्ये आत्मनि तिष्ठन्ति। एवं रत्यादयः समवाय संबंधेन दुष्यन्ते वस्तुतः सन्ति वास्तवे दुष्यन्ते सन्ति। इत्थं समवाय संबंधेन रत्यादयः दुष्यन्तादौ विशेषणानि भवन्ति। दुष्यन्तादयः ये सन्ति दुष्यन्तादिः यः वर्तते सो भेद संबंधेन अभेद संबंधेन सहृदये विशेष्यः भवति। अतः शकुन्तलादि विषयक रतिमान रतिमत दुष्यन्ता भिन्नः अहम् इति यः वर्तते बोधः स एव बोधः रस उच्यते। अत्र मानस बोधः स्वप्नेपि भवति यतो हि तत्र इंद्रियाणां निष्क्रियत्वात्
इंद्रियार्थ सन्निकर्ष न भवति। मनः सन्निकर्षेण आत्मगताः पदार्थाः प्रतीयन्ते। ते तत्र पदार्थाः अस्वादयः वस्तुतः न सन्ति, किन्तु निद्रा दोषवशात् ते तत्र प्रतीयन्ते। तस्वप्नादिः यः बोधः वर्तते, स्वप्नादिगतः यः बोधः अस्ति, कि स्वप्ने यदि कस्यचित् बोधः भवेत् अहम शकुन्तला विषयक रतिमान अस्मि इति स्वप्ने यदा भवेत् बोधः, तर्हि स बोधः अपि मानसः अस्ति, मनसा जातः अस्ति। अतः स किं रसः वक्तुं शक्यते, तर्हि उच्यते नहीं। काव्यार्थ चिंतनेन यह एतादृशः बोधः जायते, स एव बोधः रस शब्देन वक्तुं शक्यते। तदेव अग्रिमे ग्रंथे उच्यते। स्वप्नादिस्तु तादृश बोधः न काव्यार्थ चिंतन जन्मा। काव्यार्थस्य चिंतनेन जन्म अस्ति यस्य, स काव्यार्थ चिंतन जन्मा स्वाप्निक बोधः नास्ति। अतः न रसः। तस्मात् कारणात् इति यस्मात् कारणात् स रस शब्देन वक्तुं न शक्यते। अत्र कारण भेदः वर्तते। स्वप्नगतः यः अभेद बोधः वर्तते, तादृश दुष्यन्ता भेद बोधः यः वर्तते, स स्वप्नादिजन्यः निद्राजन्यः अस्ति। किंतु अयं बोधः काव्यार्थजन्यः अस्ति, काव्यार्थ भावनाजन्यः अस्ति। तो कारण भेदः वर्तते। तो कारण भेदात् स्वाप्निकः तादृशः बोधः भिन्नः, एवं च काव्यार्थजन्माजः बोधः सोपि भिन्नः वर्तते। किंच कार्यभेदः वर्तते। स्वप्नादिगतः शकुन्तलादिमद्दुष्यन्ता भेदबोधः यः भवति, स यम आनंदम प्रसूते जनयति, ततः काव्यार्थ भावनाजन्य बोधेन अन्यः आनंदः जायते। अतः कार्यभेदः अपि वर्तते। तेन तत्र न तादृशाह्लाद प्रतिपत्तिः आपत्तिः, तादृशस्य आह्लादस्य काव्यार्थजन्य बोधेन यादृशः आह्लादः जन्यते, तादृशस्य आह्लादस्य आपत्तिः प्राप्तिः स्वप्नादि बोधेन न भवति। पुनः प्रश्नः भवति यत् ज्ञानम विषयं विना न भवति। यदि सहृदयात्मनि शकुन्तलादि विषया रतिः नास्ति, वेदांती मते तु तत्र उत्पत्तिः स्वीकृता, किंतु अत्र मते तु रतिः नास्ति। यथा शुक्तिकायां रजतम नास्ति न्यायमते। तर्हि विषयं विना ज्ञानं कथं भवितुम् अर्हति?
इति शंका क्रियते। एवमपि स्वस्मिन् अविद्यमानस्य रत्यादेः अनुभवः कथं नाम स्यात्। स्वस्मिन् सामाजिकस्य आत्मनि अविद्यमानः यः वर्तते रत्यादिः, तस्य अनुभवः सामाजिकेन कथं स्यात्, कथं नाम स्यात्। तर्हि समाधानं दीयते मा एवं शंका न कर्तव्या। अयं लौकिकः साक्षात्कारः नास्ति। तो लौकिक साक्षात्कारः यः भवति, लौकिकः यः अनुभवः भवति, तत्र विषयः अपेक्षितः। लौकिकः घट यः अनुभवः स घटपटादि पदार्थ रूपं विषयं विना न भवति। अत्र तु अयं भ्रमः वर्तते। अतः भ्रमात्मके ज्ञाने यत्र ज्ञानं भवति अतस्मिन् तद्बुद्धि भ्रमः उच्यते। रजतत्वाभाववत्यां सुप्तौ रजतस्य बुद्धि भ्रमः उच्यते न्यायमते, अतस्मिन् तद्बुद्धि। तर्हि रजत भिन्ने सुक्ति रूपी पदार्थे रजतत्वस्य बुद्धि भ्रमः वर्तते। तो सुक्तिकायां तत्र रजतत्वं नास्ति, तथापि दोषवशात् तत्र ज्ञानं भवति। उच्यते न हि अयं लौकिक साक्षात्कारः रत्यादेः येन अवश्यं विषय सद्भावः अपेक्षणीयः स्यात्, अपितु अयं भ्रमः वर्तते, भ्रमात्मकं ज्ञानं वर्तते। एवं सहृदये काव्यार्थ भावनया इदं ज्ञानं जायते। शकुन्तला विषयक रतिमान् यः वर्तते दुष्यन्तः, तेन दुष्यन्तेन अहम् अभिन्नः अस्मि, अर्थात् अहं दुष्यन्तः अस्मि इति बोधः यः वर्तते तदेव स एव रसपदेन उच्यते। इत्थं पूर्वमतत्रयापेक्षया अस्य मतस्य विशेषः अस्ति, भेदः अस्ति। पूर्वमतत्रये तु प्रकारान्तरेणापि रत्यादिः एव स्थायी भावः रसपदेन उक्तः। अत्र यः बोधरूपः रसः वर्तते तत्र विशेष्य विशेषण भावस्य व्यत्यासः मने वैपरीत्यं कर्तुं शक्यते। विशेष्य विशेषण भावस्य वैपरीत्येन त्रिधा मानसबोधः भवति इति अग्रे प्रतिपादयिष्यते। अद्य एतावदेव।